शन्नो मित्रः वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिर्मुरुक्रमः नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मवादुषं प्रथमवादुषं सत्यमवादुषं तन्नामावीत् तद्भक्तारमावीत् आविर्मा आविर्भक्तारम् ॐ शान्तिः ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भुविन् विश्वतो भृद्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदहं सर्वं यद्भूतं यस्य भव्यम् उदामृतत्वस्येषाणः यथन्नेनातिरोहति ह्येतावानस्य महिमान् अधोऽध्यायात्तपूरुषः पाधो शेषा भवात् पुनः ततो विश्वं विचक्रामते शासनानशनेयभिः तस्मात् धीरानजायत विराजो हतिपूरुषः स जातो हत्यर्क्षत पश्चाद्भूमि मथो पुरः यत्पुरुषेण हविषा देवा यद्यज्ञमधन्वत वसन्तो अस्य सीधाढ्यं ग्रीष्मयुग्म शरद्धविः सप्ताशाषण्वरिदयः त्रिशब्दसमिदकृताः देवा यद्यज्ञं धन्वानाः अभद्रं पुरुषं वसुं सम्यग्रं वर्गषे प्रोक्षन् पुरुषं जातमधृतः तेन देवायजन्तान् श्राद्ध विषयक्षयेत् तस्माद्यज्ञा शर्वकुतः युजश्यामानि जज्ञरे चन्दामुञ्चि जज्ञरे तस्माद्ध्याता अजावयः यत्पुरुषं यवधुः कदिदा व्यकल्पयन् मुखं किमस्य कौ भावु कावोरो बाधा उच्यते ब्राह्मणोश्च मुखमासीत् बाहुराजन्यकृतः ऊरुदधस्व यद्वैश्यः पव्यां भूमि विषक्षोत्रात् तथा लोकाभुम् अकल्पयन् वेदाः भेदं पुरुषं महान्तं आदित्यवर्णं तमसस्तु परस्तात् ॐ सहस्रशीरुषं देवं विश्वाक्षं विश्वसम्भुवम्